वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धम् सारवद्विश्वतोमुखम् अल्पाक्षरमसन्दिग्धम् अल्पाक्षरमसन्दिग्धम् सारवद्विश्वतो सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रम् सूत्रविदो विदुः। अस्तोभमनवद्यं च सूत्रं सूत्रविदो विदुः। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते उक्तानुक्तादुरुक्तानां उक्तादुरुक्तानां चिन्ता चिन्ता यत्र यत्र प्रवर्तते प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः। तं सङ्ग्रन्थं ग्रन्थं वार्तिकं वार्तिकं प्राहुः प्राहुः वार्तिकज्ञामनीषिणः। वार्तिकज्ञानमनीषिणः प्रत्यया शिवसूत्राणि आदेशा आगमस्तथा प्रत्ययाशिव प्रत्ययाशिवसूत्राणि सूत्राणि आदेशा आदेश आगमस्तथा आगमास्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः। धातुपाठो धातुपाठो गणपाठ गणपाठ उपदेशाः उपदेशाः प्रकीर्तिताः। प्रकीर्तिताः वयं कतिपयेषु वर्गेषु चतुर्थगणधातूनाम् इत्युक्ते दिवादिगणधातूनां सार्वधातुकलकाररूपाणि पश्यामः स्म। अग्रेपि तमेव अनुवर्तयिष्यामः। अहम् आशासे यत् भवन्तः सर्वे सम्यक् पठन्तः वर्गविषयाणाम् अनुसरणं कुर्वन्तः इति। गतवर्गे दिवादिगणस्य इत्तुपदा धातूनां लकाररूपाणि सार्वधातुकलकाररूपाणि दृष्टवन्तः। पूर्वम् अत्तुपदा धातवः, गतवर्गे इत्तुपदा, अद्य उत्तुपदा
धातूनां लकाररूपाणि द्रक्ष्यावः। तत्पूर्वं राम, भवतः छात्रः कथम् अस्ति? तस्य अपघातम् अभवत् किल श्वः। कथम् अस्ति? कुशलं वा? शनैः पुनः कृपया वदतु शनञ्जी कृपया। भवतः छात्रः भवतः छात्रः श्वः तस्य अपघातः अभवत् किल, एक्सिडेंट। ओ accident. तस्य your student met with an accident yesterday, right? Day before yes. Oh, day before yesterday, not yesterday. Okay. So, क्षम्यतां। कथमस्ति? श्वः परश्वः न तु श्वः, ह्यः। मया किम् उक्तं? श्वः उक्तं, क्षम्यताम्। परह्यः अभवत्। परह्यः भवान् उक्तवान् भवतः छात्रस्य अपघातः, एक्सिडेंट अभवत् इति। कथमस्ति? कुशलं वा? आम्। श्वः हम्म। सम्यक् अस्ति। विद्यार्थी भविष्यति। सम्यक् अस्ति। विद्यार्थिनः पद एका एका अस्ति। किमस्ति? एका एका पादङ्गुली पादाङ्गुल्याम् अपघातः अभवत् किल? अल्पविगतः अल्पः विगतः। काचित् चिन्ता नास्ति किल? Nothing to worry about, right? No problem. चिन्ता नास्ति। चिन्ता नास्ति। ओके, सम्यक्, कुशलम् अस्ति। अत्उपदा, ओके। अत् उपदा धातु। अत् उपदा इत्युक्ते यस्य धातोः पदावर्णः कारः। संस्कृतभाषा व्याकरणभाषायाम् एका स्थैली अस्ति, वेदान्तभाषायाम् एका स्थैली अस्ति, व्यावहारिकभाषायाम् अन्या स्थैली अस्ति। So 3 different styles are there in Sanskrit, speaking Sanskrit. व्याकरण स्थैली चिन्तयामि, अहं मन्ये वयं जानीमः इति। व्याकरण स्थैली, the words, the spoken, the language what we use in व्याकरणं, that we are familiar with easy. वेदान्त संस्कृतम् अपि सुलभम् एव। सुलभम् इत्युक्ते वयं जानीमः किञ्चित् वेदान्तविषयम्, अतः सुलभम् इति अहं मन्ये। किन्तु भाषायां, भाषा संस्कृतं, तत्रैव अभ्यासः आवश्यकः। व्यावहारिकभाषायां यथा आङ्ग्लभाषायां वा मातृभाषायां वा व्यवहारं कुर्मः, तथा संस्कृतभाषायाम् अपि व्यवहारं कर्तुम् अधिकं प्रयत्नं तत्र आवश्यकं भवति। यतः वयम् अस्माकं मातृभाषायाम् अथवा आङ्ग्लभाषायां चिन्तयित्वा एव बुद्धोऽप्येव तस्य अनुवादं कृत्वा संस्कृते वक्तुं प्रयत्नं वयं कुर्मः किल। तत् तेन भाषायाः शैली इत्युक्ते भाषायाः शैली सम्यक् न भवति। यथा मातृभाषायां विना प्रयत्नेन यथा वयं मातृभाषायां वदामः
भाषणं कुर्मः तद्वदपि संस्कृतभाषायाम् अपि करणीयं, किन्तु तत्र अभ्यासः आवश्यकः। अभ्यासं कृत्वा कृत्वा एव, यथा उदाहरणार्थं किं खादितवान्, भवतः छात्रः कथम् अस्ति, तस्य यः क्षम्यतां परक्यः किञ्चित् अपघातः, कश्चित् अपघातः भवति इति मया श्रूयते, कथम् अस्ति इति। परक्यः डे बिफोर् यस्टर्डे अपघातः, एक्सिडेण्ट् इति शब्दज्ञानमपि आवश्यकं, वोकाबुलरि तदपि आवश्यकं। व्यावहारिकभाषायां ये शब्दाः वयं व्यावहारिके पुनः पुनः तेषां प्रयोगं कुर्मः, तेषां ज्ञानम् आवश्यकं। यथा उदाहरणार्थं प्रातः के कार्याणि किं कार्याणि प्रातः उत्थाय किं कुर्मः, तद्वत् यदा प्रातः उत्थाय दन्तकुर्चां कृत्वा आरभ्य अस्माकं दैनन्दिनकार्याणि भवन्ति किल, किं कुर्मः इति तत्र एका सूची कृत्वा, लिस्ट् सूची कृत्वा, I got up at so and so time, then I took bath, then I did puja, I did japam, I did japam, then I had breakfast, then I went to the office. I went to office by some means of transport, by bus, by car, by some vahan. So all this, that is, or I will go. Bhutakale, Bhavishyakale, Vartamane kale api. एतानि वाक्यानि लेखितुमपि शक्यते अथवा मनसि एव वक्तुमपि शक्यते। कृत्वा कृत्वा लौकिकभाषावर्धनं भवति। संस्कृतव्याकरणभाषा तु भवति एव, यतः वयं संस्कृतभाषा या परिभाषाः सन्ति तेषां प्रयोगः पुनः पुनः वयं दैनन्दिनकक्षायां कुर्वन् स्मः। तद्वत् वेदान्तभाषायामपि ये शब्दाः प्रयुज्यन्ते तदपि दैनन्दिनश्रवणेन तद् ज्ञानमपि अस्माकं भवति, किन्तु व्यावहारिकभाषाज्ञानं कथं भवति, तदर्थं विशेषप्रयत्नः करणीयः, कृत्वा एव भवति। Understand what I say? Sanskrit language can be can divide three types. Another one type is Sahitya Bhasha, that is different. Classical language, literature. Oh. Kavya, Raghuvamsha, ityadi. But these three, one is Vyakarana, since we are learning Vyakarana. So Vyakarana Sanskritam. So Vyakarana Sanskrit, that is Sulabha, that is day in day out we are using. Sthaniya, Desha, Dhatu, Pada, Graha, Agakaryam, Riddhi, etc. Right? Second, that is Vyakarana. Next one is Vedanta. Vedanta, we know Stula, Sukshma, Kana, Sharira, Vitiriktaha, Atma, Hastadre, Sakshi, Atma, what definition, and then Brahma, Satyam, Jagan, Mithya, ityad, right? That is also, since we use it frequently. Third one is Vyavaharika. Speaking in the Vyavaharika language is alone requires a lot of practice. You have to speak. You have some small dictionary, or you have some notebook, personal notebook, where you can write down all the words which you use frequently daily. English, or just imagine what English words also, what you use frequently. Assume that you go to a shop, you are buying something, what do you ask? Because we know Samskrita Vyakaranam doesn't mean we can fluently talk in Sanskritam when you go to the shop, ask for something. Not possible. But you know, Apanam, or you know what to buy, Kri Dhatu, all those things you know. But when it comes to speaking, because we have not done practice, abhyasa, that is why. So those words have to be collected sentences,
And those words repeatedly if you use, then it becomes yours. The same thing you are going to speak. And speaking, then it will grow further. At another level, it will go. You will start speaking some long sentences. And further speak, those sentences you will refine and slowly become poetic, something like that. Yes, possible. So it takes many years, a lot of effort also required. So, like for example, your friend, your student met with an accident. That is accident is a common thing, but you have to express it. How do you tell? Right? You have to tell. Or you say, my wife gave birth to a new baby, a child baby, girl baby, boy baby. Yeah, what do you have to say in Sanskritam? Now my child has joined the school, kindergarten, doing the standard, whatever standard, right? So all this Vyavaharika language, that's important. That comes only by practice. Okay, anyway. So three types of language are there. To some extent, we are familiar with two. But what about the other one, third one? Vyavaharika Bhasha. Vyavaharika Sambhashana. Okay. इदानीम् अद्य उत्तुपदा धातवः उत्तुपदा धातवः उकारः you can easily say उकारः उपदा यस्य धातुः समास उत्तुपदा धातवः धातुः अस्ति ईशुचिर् अत्र ईशुचिर् अत्र के वर्णाः इत्वर्णाः के वर्णः के वर्णाः इत्वर्णाः इङ् वर्णः ईङ् अस्ति किल इङ् वर्णः इङ् वर्णः च किं कः द्विस्वरः इङ् दीर्घ इङ् वर्णः इङ् वर्णः ईं न तु ईं sorry क्षम्यतां ईन् इम् ईन् and im nasalized anunasika ivarnah arna in in the तत्तु कठिनमेव nasalized अनुनासिक दीर्घ इकारः अनुनासिक ह्रस्व इकारः इति द्वौ वर्णौ केवलं द्वौ वर्णौ कति वर्णाः सन्ति द्विवर्णौ स्वरौ रेपः च द्वे स्वरौ ओके द्वे स्वरवर्णौ अनन्तरं रेपः च रेपः अन्तिमवर्णः अन्तिमव्यञ्जनं रेपश्च इत्संज्ञा अस्ति अतः कति इत्वर्णाः त्रयः किन्तु अत्र प्रश्नः अस्ति उत्तरं ददातु इ इति इत्वर्णः तेन किं भवति वाचस्पति ईचिर् इति औपदेशिकधातुः तत्र ह्रस्व इकारस्य इत् संज्ञा अस्ति तेन किं भवति तेन सूत्रेण किं भवति किं सूत्रं सूत्रेण किं सूत्रं किं सूत्रेण उपदेशे अनुनासिक न कथम् इति न प्रश्नः मया न पृष्टं कथम् इत्वर्णः इति
नी रस्वैकारः इत्वर्णः तेन किं भवति? What happens because of that? तस्य लोपः लोपः तु भवति एव, इत्वर्णानां लोपः एव भवति। तेन रस्व इक् रस्व ओ इकारः इत् इत् रूपेण अस्ति, तेन किं भवति? ओ ओके ओके वाचस्पति इतो तो नुं दतो इदितो नुं धातोः तद्भवति वा? तदेव मम प्रश्नः। तद्भवति वा? इदितो नुं धातोः भवति वा? न भवति। किमर्थं न भवति? इदितो नुं धातोः इति अत्र तस्मिन् सूत्रे तत्र उक्तम् अस्ति, केवलं विवरणः रस्व इकारस्य इत् संज्ञा अस्ति चेत् नुम् आगमः भवति। अत्र इर् इति अस्ति, इर् इति इत् संज्ञा अस्ति, तेन एकं वार्तिकम् अस्ति, इर् इत् संज्ञा वाच्या इति एकं वार्तिकम् अस्ति, इर् इत् संज्ञा वाच्या, तेन इर् इत् संज्ञा भवति। अतः न इट् नुम् आगमः भवति। यदि नुम् आगमः भवितव्यः, तत्र रेपस्य किम् आवश्यकम्? इचि इति एव वक्तुं शक्यते किल? रेपः अस्ति, अतः नुम् न भवति। इर् इत् संज्ञा वाच्या इति वार्तिकेन इर् इत् संज्ञा वाच्या इति वार्तिकेन इत् भवति, अतः लोपः भवति। विवर्णः इकारः इत् वर्णः, किन्तु रेपः परः अस्ति, तेन इर् इति इत् संज्ञा अस्ति अस्य, न तु केवलम् इत् इकारस्य इत् न, तेन नुम् आगमः न भवति। अतः एव वार्तिकेन एतत् ज्ञापितं भवति, नुम् न भवति। इर् इत् संज्ञा वाच्या। इर् इति यत् अस्ति धातुविव द्रष्टुं शक्यते, तस्य इत् संज्ञा अस्ति, तेन तस्य लोपः भवति, इर् लोपः भवति, न तु केवलम् इकारः, अतः नुम् आगमः भवति एव। यदि नुम् आवश्यकं तर्हि रेपः किमर्थम् अस्ति? अत्र किं प्रयोजनं रेपस्य? इत्वन् रेपस्य किमपि प्रयोजनं नास्ति। इर् इति रेपः अत्र रेपः अपि अनुबन्धरूपेण अत्र अस्ति, तेन इर् एव इत् संज्ञा टुगेदर्। इर् इकारः रेपः द्वयोः मिलित्वा इरः इत् संज्ञा वाच्या इति वार्तिकेन इत् संज्ञा भवति। अतः इत् संज्ञकानां वर्णानां लोपं कृत्वा शुच् इति एव रूपं अवशिष्यते। अवगम्यते वा? Right? Understand. Okay, very nice. See, if it is idit dhatu, अतः idit dhatu न इरित् धातु, एषः धातुः न तु इदित् धातुः, इरित् धातुः, राइट? तेन धातुः इरित् धातु, इरित् धातुः भवति, न तु इदित् धातुः। इरित् धातुः नुम् भवति वा? न भवति। Therefore doesn't come. इदितोः एव नुम्, न तु इरितोः, तेन नुम् न भवति। शुच् इति एव रूपं। शुच् इति युक्ते किं? पूति भावे। पूति इत्युक्ते किं? क्लीन्, पूति भावे, in the sense of
cleanliness, to clean, पूति भावे, शुच, to clean, purify, तस्मिन् अर्थे धातुः प्रयुज्यते। द्विवादिगण धातुः। इदानीं द्विवादिगण धातोः रूपं वदतु वाचस्पति। लट् रूपं किम्? सुच्यति सुच्यतः सुच्यन्ति सुच्यसि सुच्यतः सुच्यतः सुच्यामि सुच्यावः सुच्यामः। लङ् रूपं रमा। अशुचत् अशुचताम् अशुचन् अशुचः अशुतम् अशुतः अशुचम् अचुवा अशुचाव अशुचाम। अशुचम् अशुच्यम् अशुच्याव अशुच्याम। यस् अशुचम् अशुच्यम् अशुच्यत् अशुच्यत् अशुच्यताम् अशुच्यन् किल। अशुच्यः अशुच्यः अशुच्यतम् अशुच्यतम् अशुच्यत अशुच्यम् अशुच्याव अशुच्याम। एषः उभयपदी धातुः उभयपदी परस्मैपद रूपाणि अपि सन्ति। वाचस्पति भवान् वदतु लङ् लकारस्य परस्मैपद रूपाणि। लम् लम् राम ahora Peter. वाचस्पति लम् परस्मैपद और लम् आत्मनेपद? आत्मनेपदी आत्मनेपद रूपाणि। असुच्यत असुच्य असुच्यत असुच्येताम् असुच्यन्त असुच्यथाः असुच्येथाम् असुच्यध्वम् असुच्ये असुच्यावहि असुच्यामहि। सम्यक्। शुच् इति धातुः भवादिगणे अपि अस्ति। तत्र किं रूपं भवति? शुच् भवादिगण शुच् धातोः लट् रूपं लिङ् रूपं। लट् रूपं वदतु प्रथमपुरुष एकवचनरूपं। शोचति शोचति। लङ् रूपं अशोचत् अशोचत्। शुच् लट् मध्यमपुरुष एकवचनरूपं किम्? शोषतः मध्यमपुरुष एकवचनं सारी शोचसि शोचसि। लङ् मध्यमपुरुष एकवचनं किम्? अशोचः अशोचः। यदि अनु उपसर्गः अस्ति तेन किं रूपम्? अनुशोचसि। अनुशोचसि अत्र अन्वशोचः। अन्वशोचः अन्वशोचः। भगवद्गीता श्लोके भगवद्गीतायां तृतीयाध्यायस्य एकादश श्लोकः। अशोच्यान् अन्वशोचस्त्वं त्वम् अन्वशोचः। अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे। तदेव त्वम् अन्वशोचः मध्यमपुरुष एकवचनं। हे अर्जुन त्वम् अन्वशोचः अशोच्यान् प्रति। Those who should अशोच्यान् कृत्य should not be grieved. You are grieving, you were grieving for him, them for them. तस्मिन् श्लोके शुच् धातुः अन्यः अर्थः भवति किम्? द्वादिगणे धातोः अर्थः शोके इति अर्थे प्रयुज्यते। अस्मिन् द्विवादिगणे धातोः अर्थः भिन्नः पूतिभावे। द्वादिगण धातोः अर्थः
शोके शुच् शोके इति अर्थे प्रयुज्यते अत्र पूतिभावे भूति भावे क्लीन् पूङ् इति इत्युक्ते क्लीन् पवनं प्यूरिफै भिन्नार्थौ धातौ वादिगणे यः धातुः वर्तते तस्य अर्थः अस्मात् धातोः भिन्नः तत्र शोके अर्थे अत्र पूतिभावे अर्थे अवगम्यते भवतु लोट् रूपं वदतु वाचस्पति दिवादिगण शुच् धातोः लोट् रूपं परस्मै पदरूपम् शुच्यतु शुच्यतां शुच्यन्तु शुच्यतं शुच्यत शुच्यानि शुच्याव शुच्याम आत्मनेपदरूपं वाचस्पति राम लोट् शुच्यतां शुच्येतां शुच्यन्तां शुच्यस्व शुच्येतां शुच्यध्वं शुच्यै शुच्यावहै शुच्यामहे राम लिङ्ग् रूपं परस्मै पदरूपं शुच् धातोः शुच्येत शुच्येतं शुच्येयुः शुच्येतां न तु शुच्येतं शुच्येत् शुच्येतां शुच्येत शुच्येतां शुच्येयुः शुच्येः शुच्येतं शुच्येत शुच्ये शुच्येयं शुच्येव शुच्येम वाचस्पति आत्मनेपद रूपं शुच्येत शुच्येयातां शुच्येरन् शुच्येत्थाः शुच्येयाथां शुच्येध्वं शुच्येय शुच्येवहि शुच्येमहि सम्यक् उक्तवान् अत्रापि प्रत्ययः कोऽपि भवतु यदि अजादि प्रत्ययः कोऽपि भवतु पित्वा अपित्वा अजादिप्रत्यये परे केवलं सन्धिकार्यम् एव भवति किल अदन्त अङ्गत्वात् सार्वधातुकपित्प्रत्यये परे अथवा अपित्प्रत्यये परे अङ्गकार्यम् अत्र भवितुं न अर्हति अजादिविभक्तिप्रत्यये परे केवलं सन्धिकार्यम् एव भवति अतः अत्र पश्यतु अशुच्यध्वम् अत्र किं भवति सन्धिकार्यमपि नास्ति अशुच्यत्वं तद्वत् युज् धातु युज् इति अन्य ऋतुपद धातुः अस्मिन् गणे अस्ति युज् इति धातु अन्य गणेषु अपि वर्तन्ते युजुर् इति चिन्तयामि रुदादिगणे अपि अस्ति युजिर् योगे दिवादिगणे अपि अस्ति समादौ वर्ते युज् धातु तस्य रूपं किं भवति आत्मनेपदी धातुः तत्र युज इति रूपं तेन युज् समादौ समादौ इत्युक्ते किं समादौ इति गीतायां द्रष्टुं शक्यते युज् धातोः प्रयोगः समादौ वर्ते युक्तः इति अस्ति किल गीतायां सयुक्तः स सुखी नरः इति बहुषु प्रदेशेषु द्रष्टुं शक्यते गीतायां युज् समादौ इति अर्थे प्रयुज्यते समाधि मेडिटेशन् युक्तः इंटेग्रेटेड पर्सन इति ट्रान्स्लेशन् अनुवादः अस्ति समादौ इदानीम् आत्मनेपदी धातुः राम लट् रूपं वदतु लट् रूपं लट् रूपम् आत्मनेपदी धातु युज्यते युज्यते युज्येते युज्यन्ते युज्यसे युज्येथे युज्यद्वे युज्ये युज्ये युज्यावहे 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 युज्यामहे कस्मात् ऐ वर्ण अस्य रूपं लोट् रूपं न तु लट् रूपं वचस्पति भवान् लङ् रूपम् अयुज्यत
अयुज्येताम् अयुज्यन्त अज्यु अ- अज्यु अयुज्यथाः अयुज्येथम् अयुज्यध्वम् अयु अयु अयुज्ये अयुज्यावहि अयुज्यामहि लोट रूपम वाचस्पति वाचस्पति यु भवानेव यु युज्यताम् युज्येताम् युज्यन्ताम् युज्यस्व युज्येथम् युज्यध्वम् युज्यै युज्यावहै युज्यामहै लिंग रूपम राम युज्येत युज्येयातान् युज्येरन् युज्येत्थाः युज्येयात्थां युज्येध्वम् युज्येय युज्येवहि युज्येमहि ये युज्य वही युज्य ओके उत्पदा धातु धातवः बहवः धातवः सन्ति पश्यामः युद्ध धातु आत्पनेपदी युद्ध धातु युद्ध धातु इति युक्ते युद्ध युद्ध इत्युक्ते किं फैट् प्रहारे तदेव अर्थः धातोः युधिष्ठिरः युधिष्ठिरः युधिस्थिरः इति युधिष्ठिरः यः युद्धौ युद्धक्षेत्रे स्थिरः भवति सः युधिष्ठिरः प्रहारे अर्थे संप्रहारे प्रहारे संप्रहारे हार इति युक्ते फैट् युद्ध संप्रहारे युद्धं बैटल इत्यर्थः प्रहारे आत्मनेपदी धातुः वाचस्पति भवान् लट् रूपम् युध्यते युध्येते युध्यन्ते युध्यसे युध्येथे युध्यध्वे युध्ये युध्यावहे युध्यामहे राम लङ् रूपम् अयुध्यत अयुध्येताम् अयुध्यन्त अयुध्यथाः अयुध्येथाम् अयुध्यध्वम् अयुध्ये अयुध्यावहि अयुध्यामहि लोट् रूपम् वाचस्पति युध्यताम् युध्येताम् युध्यन्ताम् युध्यस्व युध्येथाम् युध्यध्वम् युध्याय युध्यावहै युध्यामहै लिङ् रूपम् राम युध्येत युध्येयाताम् युध्येरान् युध्येरन् युध्येथाः युध्येयाथाम् युध्येध्वम् युध्येय युध्येवहि युध्येमहि तत्र अस्मिन् विभजने अदुत्पदा धातवः विवादिगणे बहवः धातवः सन्ति ता मया लिखितम् अत्र पश्यतु कुछ कुछ औपदेशिकधातुः कुछ वाचस्पति भवान् वदतु य रूपं किं लट् रूपं कुछ लट् रूपं वदतु केवलं लट् लङ् एकवचनमेव अन्यवचनानि न आवश्यकम् न आवश्यकम् अत्र केवलम् एकवचनमेव सर्वलकाराणाम् एकवचन प्रथमपुरुषे एकवचनरूपमेव लट् रूपं वदतु वाचस्पति परस्मैपदी और आत्मनेपदी धातुः अस्ति परस्मैपदी परस्मैपदी उच्यति उच्यतः उच्यन्ति उच्यते उच्यते एव अलं लङ् रूपं ओके उच्यत् औच्यत् आटश्च वृद्धिः औच्यत् आट् आगमः भवति लोट् उच्यतु लिङ् उच्येत् उच्येत्
राम लुट विलोडने इत्यर्थः धातुः अपि लुट् लुट् इति विलोडने विलोडने इत्युक्ते किं लुण्टति विलोडने इत्युक्ते विलोडनं यथा समुद्रविलोडनं मतनम् इति अर्थः समुद्रमतनं समुद्रमतनं जानाति किम् देवाः असुराः समुद्रमतनं कृतवन्तः किल तेन किम् उत्पन्नः अभवत् अमृतम् पूर्वम् आलकालविषः अनन्तरम् अमृतम् अमृतस्य उत्पन्नः अभवत् किल समुद्रमतने मन्दारपर्वतः पर्वतः तदेव मतनरूपेण इत्युक्ते दण्डरूपेण पर्वतः कः पर्वतः नाम पर्वतस्य नाम विस्मृतवान् इदानीमेव उक्तवान् विस्मृतवान् what is that parvata name of the mountain just now I said forgot samudra matane that mandara parvata क्षम्यतां मया एव उक्तं विस्मृतवान् मन्दार पर्वतं दण्डरूपेण प्रयुज्य देवाः असुराः समुद्रमतनं कृतवन्तः विलोडने चर्निङ्ग् मतनं मन्त् धातु शेक् अस्य रूपाणि वदतु राम परस्मैपदी धातुः लुठ्यति लुण् क्षम्यतां लुठ्यति लुट् एव क्षम्यतां लुट्यति लुठ्यति अलुठ्यत् लुट्यत् लुठ्यतु लुठ्येत् लुट्येत् वाचस्पति उत उत एतदपि पूतिभावे पूतिभावे इत्युक्ते किम् इदानीमेव दृष्टं पूतिभावे क्लीन् टु क्लीन् किन्तु अत्र अन्यः अर्थः अत्र दत्तः यद्यपि पूतिभावे शुचिर्धातोः अर्थः पूतिभावे अत्र कुत धातोः अर्थः पूतिभावे किन्तु तस्य अर्थः आङ्ग्लभाषायां हिन्दीभाषायामपि उक्तः अस्ति दुर्गन्ध bad smell to have bad smell that is called puti bhava so meaning is different not same suchir dhatoh arthah puti bhave means to clean to cleanse to clean to wet here puti bhave is to wet but in the sense of that it is made unclean it is durgandha creating bad smell that is the meaning उभौ शब्दौ दीर्घ वर्णः दीर्घ एव पूति भावे एव पूति भावे तत्रापि पूति इति धातोः अर्थः भिन्नः इति चिन्तयामि तेन एव कुत धातोः अर्थः अपि शुचिर्धातोः भिन्नः यद्यपि पूति भावे इति उक्तं तथापि अर्थः अत्र भिन्नः दुर्गन्ध इति अर्थे कुत् धातुः प्रयुज्यते कृपया अत्र दुर्गन्धः अत्र एतत् अवधेयं कृपया मुट् करोतु दुर्गन्धः इत्यर्थः दुर्गन्धे इति अर्थे प्रयुज्यते तत्र रूपं तेन रूपं किं वदतु वाचस्पति एतदपि परस्मैपदी धातुः कुत्यति कुत्यति कुत्यत् अकुत्यत् कुत्यतु
कुथ्येत् ये राम उत इति धातुः अस्य धातोः अर्थः हिंसायाम् हिंसायाम् अर्थे उत् धातुः रूपं वदतु परस्मैपदी पुठ्यत् पुठ्यति हम्म अपुठ्यत् पुठ्यतु पुठ्येत् यतो ये वाचस्पति बुध एषः प्रसिद्धधातुः बुध अवगमने in the sense of अवगमने अवगमने इत्युक्ते किं learning understand understanding अवगमने अर्थे धातुः बुद्ध धातुः प्रयुज्यते बुद्ध धातुः रूपं वदतु परस्मैपदी धातुः बुध्यति बुध्यते सारी क्षम्यताम् आत्मनेपदी क्षम्यताम् बुध्यते आत्मनेपदी बुध्यते बुध्यत हम्म, बुध्यतां हम्म। बुध्येत चिन्तयामि बुद्ध धातुः भुवादिगणे अपि अस्ति भुवादिगणे परस्मैपदी रूपं परस्मैपदी धातुः तत्र किं रूपं बुद्धातोः कोऽपि बोधति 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 बोधतः बोधन्ति इति तत्र भुवादिगणे बुद्ध ज्ञाने इति अर्थे अवगमने ज्ञाने इत्यर्थे प्रयुज्यते तत्र बोधति बोधतः बोधन्ति इति रूपम् इदानीं रामः युध युध धातुः दृष्टवन्तः यद्यपि दृष्टवन्तः पुनः एकवारं युध युध धातुः संप्रहारे इति दृष्टं संप्रहारे युध्यते अयुध्यत युध्यतां युध्येत अनन्तरं राम अनु इति तत्तु अनु इति कोऽपि उपसर्गः नास्ति किन्तु प्रायेण अनु इति न तु अनु एव अनुपूर्वक रुद् धातोः अनुपूर्वक रुद् धातुः अनुपूर्वक रुद् धातुः कामे अर्थे प्रयुज्यते कामे कामे इत्युक्ते किं डिसैर् अनुरोदनम् रुद् धातुः प्रायेण अनु उपसर्गिक भवति इति चिन्तयामि अनु उपसर्गः अस्ति तेन रुद इति अपि अस्ति धातुः रुद्यति रुद्यते इति अनुपूर्वक रुद् धातुः अर्थः कामः कामे अर्थे प्रयुज्यते तस्य रूपं वदतु अनुरुध्यति अनुरुद्ध अनुरुध्यति रुद्यते आत्मनेपदी धातु अनुरुध्यते हम्म अन् अन् this oh yen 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 sandhi यन् सन्धि एव अन्वरुध्यत अन्वरुद्धत अन्वरुध्यत अन्वरुध्यत हम्म रुध्यताम् रुध्येत अनुरुध्येत वाचस्पति उध इति धातुः परिवेष्टने दुध धातु परिवेष्टने अर्थे प्रयुज्यते दुध धातु परिवेष्टने इत्युक्ते किं परितः सराउण्डेड् बै आवृतः परिवेष्टने इति अर्थे विष्टातु
परि उपसर्गक विश् धातोः वेष्ट इति ल्युट् प्रत्ययं योजयित्वा वेष्ट इति रूपं परिवेष्टने द सेन्स् आफ् सराउण्डिङ्ग् परस्मैपदी धातु वदतु त्वं बुध्यति अगुध्यत अगुध्यत बुध्यत गुध्यतु गुध्येत ये राम क्रुद्ध क्रुध इति क्रोधे क्रोधे क्रोधः अपि अस्मात् धातोः एव भवति क्रुद्धातोः एव क्रोधः इति रूपमपि निष्पद्यते क्रोध क्रुद्ध वदतु परस्मैपदी धातुः क्रुध्यति अक्रुध्यत् क्रुध्यतु क्रुध्येत् अजस्पत् क्षुध कः अर्थः क्षुद् क्षुध धातोः मम क्षुधा अस्ति इत्युक्ते किं मम क्षुधा अस्ति ऐ एम् हङ्ग्री बुभुक्षाया भोक्तुम् इच्छा बुभुक्षा डिसैर् टू ईट भुज् धातु ऐ एम् हङ्ग्री बुभुक्षा क्षुद् धातु तो बुभुक्षा अर्थे कः अजस्पति वदतु is परस्मैपद परस्मैपदी परस्मैपदी क्षुध्यति क्षुध्यत क्षुध्यतु क्षुध्येत शुद्ध शौचे अर्थे प्रयुज्यते शौचे शौचे इत्युक्ते किं शौचम् आचार शौचं क्लन्लिनेस् तस्मिन् अर्थे शुद्ध धातु शौचे प्योर् शोधनम् अस्ति किल शोधनं परस्मैपदी वदतु शुध्यति शुध्यति अशुद्ध्यत् अशुद्धम् इति वदामः किल अशुद्धः एषः अशुद्धः इस् अन्क्लीन् एतत् अशुद्धम् एतदेव अशुद्ध्यत् शुध्यतु शुध्येत् अनन्तरं कुप वजस्पत् कुप क्रोधे अर्थे प्रयुज्यते एतदपि क्रोधे अर्थे एव धातुः कुप् धातुः यति कुप्यति एकनिमिषम् धातुः क्रुध्यति कुप्यति क्षम्यतां कुप्यति यत् कुप्यति यतु कुप्येत् गुप गुप इति धातुः गुप् गुप गुप् इति धातुः बहुषु गणेषु वर्तते भिन्न भिन्न अर्थे अत्र व्याकुलत्वे व्याकुलत्वे अर्थे व्याकुल इत्युक्ते किं कन्फ्यूषन् व्याकुलः अर्जुनः प्रथम अध्याये तत्र श्लोकः अपि अस्ति व्याकुलः प्रथमाध्याये द्वितीयाध्याये पूर्वमेव अस्ति व्याकुलः भूत्वा
confusion, vyakula. व्याकुली भावः, confusion, व्याकुलत्वे. वदतु तस्य रूपं परस्मैपदी धातु राम. गुप्यति, गुप्यति, अगुप्यत्, अगुप्यत. गुप्यतु, गुप्येत्. ये युप विमोहने. विमोहने इत्युक्ते किं? विमोहने, विमोहने इति रूपं मुक् धातोः. मुक् धातोः विमोहने इति रूपं. युप विमोहनं, डेलूषन्, विमोहनम् इति विमोहने. व्याकुलं, व्याकुलत्वे, व्याकुलत्वे विमोह, डेलूषन्, सेम मीनिंग. युप धातु वाचस्पति. युप्यति. अयुप्यत्. अयुप्यत्. युप्यतु. युप्येत्. रूप, रूपा, रूप धातु. एतदपि विमोहने अर्थे एव प्रयुज्यते. राम. रुप्यति, रुप्यति, रुप्यत्, रुप्यते, रुप्यतु, रुप्यतु, रुप्येत्. उप एतदपि विमोहने एव. लुप् इति धातुः Same. विमोहने अर्थे एतदपि वाचस्पति. लुप्यति. लुप्यति, लुप्यत्. लुप्यतु. लुप्येत्. लुभ, लुभ इति धातुः लुप् धातुः कः अर्थः? लुभ इति लोभः इति रूपं लुप् धातोः एव भवति. लोभः इति रूपं कथम् इति तर्हि लुप् धातोः गञ् प्रत्ययं लोभयित्वा लोभ, टु डिसैर्, ग्रीड, गार्ध्ये अर्थे प्रयुज्यते. गार्ध्ये परस्मैपदी धातु. प्रलोभनम् इत्युक्ते ग्रीड, प्रलोभनं, मोहनं. वाचस्पति राम. लुभ्यति, अलुभ्यत्, लुभ्यतु, लुभ्येत्. लुभ्येत्. वाचस्पति. शुभ, शुभ इति धातुः क्षुब् धातुः. संचलने Have to leave early today. Thank you so much. Yes, sir. Okay. धन्यवादः. धन्यवादः. शुभ धातोः रूपं वाचस्पति. यति. एतदपि परस्मैपदी धातुः एव. क्षोभः, agitation, and all from this dhatu only. क्षोभति, क्षुभ्यति. देशो यं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः. In the Shanti Pata, Swasti Pata, this comes Lobh, Kshobaha. Desho yam ayam desha Kshobaragita, without any revolt, without any agitation. Kshobaha is disturbance, agitation. Manokshobaha also we can say. The Kshoba, Manaha, Kshobaha, the agitation of the mind. Okay, Akshubhyat, then Shubhyatu. Shubhyatu, Shubhyet.
Okay. We'll stop here. Okay. केचित् धातवः सन्ति आगामिकक्षायां पश्यामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः. Dhanyavada. You want these notes? Yes. But it's not yet complete, but but practice this for different forms and remember the meaning and try to, not all important dhatus, whatever it is. As many dhatus we know, we'll have a good vocabulary also. One book I think I sent you, Chitrapada Kosha. Do you remember? Yes. Yes. In our class I said, the last part of that book got all the Kriya Padam, like roasting, eating, different, the actions for which the Kriya Padams are given. Just like said roasting, grooming, dusting, all Kriya Padams are there. It's useful for Vyavaharika language. Just see, we'll discuss. Okay. Thank you. Dhanyavad.